भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः
पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि
शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य
परात्पनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्पनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्पनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्पनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्पनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्पनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्पनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्पनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्पनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्पनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्पनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्पनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्पनः
मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय
न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय
न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय
न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय
न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय
न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय
न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय
न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय
न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय
न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः। ॐ भैरवः पूर्णरूपो हि शक्रस्य परात्मनः मूढास्तेवेय न जानन्ति मोहिताः शिवमायया। ॐ हं शं नं गं कं सं खं महाकालभैरवाय नमः।